ओम शनि देव सविता दुरितानि परासुव यद्भद्रं तन्नासुव ओम हिरण्यगर्भः समावर्तताग्रे भूतस्य जाता पतिरेक आसीत् सदा धारयामुते कस्मै देवाय हविष विधेम ओम ह आत्मदा बलदा यस्य विश्व उपासते शिशम यस्य देवः यस्य छाया अमृतम यस्य मृत्युः कस्मै देवाय हविषा विधेम ओम येन द्यौरुग्रह पृथ्वी च दृढा येन स्वैस्तभितं येन नाकः योऽन्तरिक्षे रजसो विमान कस्मै देवाय हविषा विधेम ओम प्रजापते न त्वदेतानन्यो विश्वाजातानि परिताबभूव यत्कामास्ते जूमसनोऽस्तु वयं श्यामपतयोरयीणाम् ॐ सानो बन्धुर्जनिता सविधाता धामानि वेदभुवनानि विश्वा यत्र देवाः अमृतमहनशान स्त्रिदितिये धावन्नध्यरयन्ताम् ॐ अग्नेनय सुभधाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोधस्मज्जूनाणमेनो भूयिष्ठान्ते नम उक्तिं विधेमः।